लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम्। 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 लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं
गोक्षीरसारघनसारपटीरवर्णम् वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसम् पक्षीन्द्रशैलभवनं भवनाशमीशम् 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 गोक्षीरसारघनसारपटीरवर्णम् वन्दे कृपानिधिं महोबिलनारसिंहम्
लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं
गोक्षीरसारघनसारपटीरवर्णम् वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् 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 गोक्षीरसारघनसारपटीरवर्णम् वन्दे कृपानिधिं महोबिलनारसिंहम्
लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशं
गोक्षीरसारघनसारपटीरवर्णम् वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसम् पक्षीन्द्रशैलभवनं भवनाशमीशम् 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 गोक्षीरसारघनसारपटीरवर्णम् वन्दे कृपानिधिं महोबिलनारसिंहम्
लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम् लक्ष्मीकटाक्षसरसीरुहराजहंसं पक्षीन्द्रशैलभवनं भवनाशमीशम् गोक्षीरसारघनसारपटीरवर्णं वन्दे कृपानिधिं महोबिलनारसिंहम्